समनुस्मृततावकाङ्घ्रियुग्मः समनुपङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तरायहीनं चरितं ते कथयन् सुखं विनाय समये खलु तत्र कर्दमाख्यः दुहिनच्छाय भवस्तदीयवाचा दुतस्तर्गरसोऽरिसर्गरम्यं भगवन् स्वामयुतं समाशिषेवे गरुडोपरि कालमेघक्रमं विलसत्केरि सरोजपाणिपद्मम् हसितोल्लसिताननं विभोत्वं वपुराविष्कुरुषे स्म कर्दमाय सुवते पुरकावृताय तस्मै मनुपुत्रीं दयितां नवाविपुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चापनुगृह्य निर्गतो भूः तमनुश्चतरूपयामहि स्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात्कर्दममागतिप्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्शननिवृतोऽपि तस्यां दृढशुश्रूषणया ददौ प्रसादम् न पुनस्त्वदुपासनप्रभावात् लयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देवपथेषु देवहूत्या शतवर्षमसव्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुकोऽन्यवार्षीत् निजभर्तृगिरा भवन्निषेवा निरतायामस देवदेवहूत्यां कपिलस्त्वमजा यथा जनाना प्रथयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मदसर्वस्वमुपाश्रयन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात्।